ओम श्री बटुकभैरवाय नमः। श्री बटुकभैरव शतनाम स्तोत्रम्। आवधूधारन् बटुकभैरव स्तोत्रम्। ओम मेरुपृष्ठे सुखासनं देवदेवं जगद्गुरुं शङ्करं परिपप्रच्छ पार्वती परमेश्वरम्। श्री पार्वती उवाच भगवन् सर्वधर्मज्ञ सर्वशास्त्रागमादिषु आवधूधारणं मन्त्रं सर्वसिद्धिप्रदं नृणाम् सर्वेषां चैव भूतानां हितार्थं वाञ्छितं मया विशेषतस्तु राज्ञां वै शान्तिपुष्टिप्रसादनम् अङ्गन्यास करन्यास देहन्यास समन्वितं वक्तुमर्हसि देवेश मम हर्ष विवर्धन। ईश्वर उवाच शृणु देवी महामन्त्रमापुदुधार हेतुकम् सर्वदुःखप्रशमनम् सर्वशत्रुविनाशनम् अपस्मारादिरोगाणां ज्वरादीनां विशेषतः नाशनं संरतिमात्रेण मन्त्रराजमिमं प्रिये ग्रहरोगभयानां च नाशनं सुखवर्धनम् स्नेहाद्वक्ष्यामि ते मन्त्रं सर्वसारमिमं प्रिये सर्वकामार्थदं पुण्यं राज्यभोगप्रदं नृणाम् आवधूधारणमिति मन्त्रं वक्ष्याम्यशेषतः प्रणवं पूर्वमुद्धृत्य देवी प्रणवमुद्धरेत् बटुका इति वै पश्चादापदुद्धारणाय च पूर्वं तथा पश्चाद् बटुकाः पुनः क्षिपेत् देवी प्रणवमुद्धृत्य मन्त्रोद्धारमिमं प्रिये मन्त्रोद्धारमिमं देवी त्रैलोक्ये चातिदुर्लभम् अप्रकाश्यमिमं मन्त्रं सर्वशक्तिसमन्वितम् स्मरणादेव मन्त्रस्य भूतप्रेतपिशाचकः विद्रवन्त्यतिभीता वै कालरुद्रादिप्रजः पठेद्वा पाठेद्वापि पूज्येद्वापि पुस्तकम् नाग्निचौर्भ्यं तस्य ग्रहराजभयं तथा न च मारिभ्यं किञ्चित् सर्वत्र सुखवान् भवेत् आयुरारोग्यमैश्वर्यं पुत्रपौत्रादिसम्पदः भवन्ति सततं तस्य पुस्तकस्यापि पूजनात् न दारिद्र्यं न दुर्भाग्यं नापदाम्भयमेव च। पार्वती उवाच क एष भैरवो नाम आपदुधारणो मतः त्वया च कथितो देव भैरवः कल्पवित्तमः तस्य नाम सहस्राणि अयुतान्यर्बुदानि च सारमुद्धृत्य तेषां वै नामाष्टशतकं वद यानि संकीर्तयन्मर्तः सर्वदुःखविवर्जितः सर्वान् कामान् वाप्नोति साधकः सिद्धिमेव च। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि भैरवस्य महात्मनः आवधूधारणसेदं नामाष्टशतमुत्तमम् सर्वपापहरं पुण्यं सर्वापत्तिविनाशनं सर्वकामार्थदं देवी साधकानां सुखावहम् सर्वमङ्गलमाङ्गल्यं सर्वोपद्रवनाशनम् आयुष्करं पुष्टिकरं श्रीकरं च यशस्करम् नामाष्टकशतस्यासच्छन्दोऽनुष्टुप् प्रकीर्तितम् बृहदारण्यको नाम ऋषिर्देवोऽथ भैरवः अष्टबाहुं त्रिनयनमिति बीजं समाहितम् शक्तिकं कीलकं शेषमिष्टसिद्ध्यो नियोजयेत् सर्वकामार्थसिद्ध्यर्थं विनियोगः प्रकीर्तितः देहान्तन्यासकं चैव पूर्वं कुर्याच्च साधकः
ह्रीं बीजं बटुकः शक्तिः प्रणवः कीलकं मतम् आरोग्यायुर्भीष्ट श्रीसिद्ध्यर्थं विनियुज्यते भैरवं मूर्धन्यस्य ललाटे भीमदर्शनम् नेत्रयोर्भूतहननं सारमेयानुगं भ्रुवोः कर्णयोर्भूतनाथं च प्रेतवाहं कपोल्यः नासापुटस्थयोश्चैव भस्माङ्गं सर्पभूषणम् अनादिनाथं सौम्य च शक्तिहस्तं गले न्यसेत् स्कन्धयोर्दैत्यशमनं बाह्वोरुतुलतेजसम् पाणिः कपालिनं न्यस्य हृदये मुण्डमालिनम् शान्तं वक्षस्थले न्यस्य स्तन्युः कामचारिणम् उदरे च सदा तुष्टं क्षेत्रेशं पार्श्वयोस्तथा क्षेत्रपालं पृष्ठदेशे क्षेत्रज्ञं नाभिदेशके पापोघनाशनं कट्यां बटुकं लिङ्गदेशके गुदे रक्षाक्रम्यस्य तथोर्वो रक्तलोचनम् जानुनोर्घुर्घुरारावं जङ्घ्यो रक्तपाणिकम् गुल्फिः पादुकासिद्धं पादपृष्ठे सूरेश्वरम् आपादमस्तकं चैव आपदुद्धारकं तथा पूर्वे डमरुहस्तं च दक्षिणे दण्डधारिणम् खड्गहस्तं पश्चिमे च घण्टावादनमुत्तरे आग्नेय्यामग्निवर्णं च नैऋत्यं च दिगम्बरम् वायव्यां सर्वभूतस्थमैशान्यं चाष्टसिद्धम् ऊर्ध्वं खेचारणं न्यस्य पाताले रौद्ररूपिणम् एवं न्यस्य च देहे स्वे षडङ्गेषु ततो न्यसेत् रुद्रमङ्गुष्ठयोर्न्यस्य तर्जनयोस्तु शिखीमुखम् शिवं मध्यं योर्नयास्यानामिकायं त्रिशूलिनम् ब्रह्मणं तु कनिष्ठायं तलयोस्त्रिपुरान्तकम् मासाशिनं कराग्रे तु करपृष्ठे दिगम्बरम् हृदये भूतनाथाय आदिनाथाय मूर्धनि आनन्दपदपूर्वाय नाथायाथ शिखासु च सिद्धस्थावरनाथाय कवचे विन्यसेत्तथा सहजानन्दनाथाय न्यसेन्नेत्रत्रेषु च परमानन्दनाथाय अस्त्रं चैव प्रयोजयेत् एवं न्यासविधिं कृत्वा यथावत् तदनन्तरं ध्यायेच्चैव महेशानि साधकः सर्वसिद्धये ध्यानं तस्य प्रवक्ष्यामि यथा ध्यात्वा पठेन्नरः शुद्धस्फटिकसङ्काशं सहस्रादित्यवर्चसम् नीलजीमूतसङ्काशं नीलाञ्जनसमप्रभम् अष्टबाहुं त्रिनयनं चतुर्बाहुं द्विबाहुकम् द्रष्टराकरालवदनं नुपुरारवसङ्कलम् भुजङ्गमेखलं देवमग्निवर्णशिरोरुहम् दिगम्बरं कुमारेशं बडुकाख्यं महाबलम् खड्वाङ्गमसिपाशो च शूलं दक्षिणभागतः डमरुं च कपालं च वरदं भुजगं तथा अग्निवर्णसमोपेतं सारमेयसमन्वितम् ध्यात्वा जपेत सुसन्तुष्टः सर्वान् कामान् वाप्नुयात् सात्विक ध्यान वन्दे बालं स्फटिकसदृशं कुन्तलोद्भासि वक्त्रम् दिव्यकल्पेन वमणिमहे किङ्कणीनुपुराढ्यः दीप्ताकारं विशदवदनं सुप्रसन्नं महेशम् हस्ताब्जाभ्यां बटुकमनिशं शूलखड्गोदधानम् अर्थात स्फटिक मणि के समान आभा वाले
केशों से सुशोभित दीप्तिमान मुख वाले, नवीन मणि में घुंघरू नुपुर आदि दिव्य आभूषणों से प्रकाशित शरीर वाले, कमल सदृश हाथों में त्रिशूल और खड़ग धारण करने वाले, विशाल मुख वाले, बाल रूप, सदा प्रसन्न रहने वाले महेश्वर बटुक भैरव की मैं सदा वंदना करता हूं। राजस ध्यान। उद्यत भास्कर सन्निभम त्रिनयनम रक्तांगरगस्त्रजम समेरास्यं वरदम कपालम भयम शूलम दधानम क्रहे नीलग्रीव मुदार भूषण युतम शीताशुखंडोज्ज्वलम बंधुकारण वाससम भयहरम देवम सदा भावेत। अर्थात उदीयमान सूर्य के समान प्रभा वाले, तीन नेत्र वाले, रक्त चंदन की माला से शोभित, हास्यमय मुख वाले, हाथों में वर मुद्रा, कपाल अभय मुद्रा तथा त्रिशूल धारण करने वाले, नीलकंठ वाले, प्रशस्त आभूषणों से युक्त, चंद्रकला द्वारा उज्जवल प्रतीत होने वाले, बंदूक पुष्प के समान लाल वस्त्र धारण करने वाले और भयहर्ता भैरव देव का सदा ध्यान करना चाहिए। तामस ध्यान। दैत्य त्रैलोक्यकांतम शशिशकलधरम मुंडमालं महेशम दिग्वस्त्रम पिंगकेशम डमरुमथ श्रणीम शूलखड्गोदधानम नागम घंटाम कपालम कर्सरशिरुहैर्बिभ्रतं भीमद्रष्टरम् सर्पाकल्पं त्रिनेत्रं मणिमे विलसितकिङ्किणीनुपुराढ्यम्। अर्थात चंद्रकला से सुशोभित, मुंडमाला पहने हुए, दिशा रूपी वस्त्र से सुशोभित, पिंगल वर्ण के केश वाले, कर कमलों में डमरू, अंकुश, शूल, खड़ग, नाग, घंटा, कपाल धारण करने वाले, भयानक दाढ़ों वाले, सर्पाभूषणों एवं मणि में घुंघरूदार नुपुरों से सुशोभित तथा तीन नेत्र वाले त्रिलोकीपति महेश का ध्यान करना चाहिए। स्वरूप ध्यान। करकलित कपालः कुंडली दंडपाणि तरुण तिमिर नील व्याल यज्ञोपवीति क्रतु समय सपर्या विघ्न विच्छेद हेतुर्जयति पटुनाथः सिद्धा साधकानाम। अर्थात हाथों में कपाल और दंड धारण किए हुए, कानों में कुंडल धारण करने वाले, घनीभूत अंधकार के सदृश नीलवन के सर्प का यज्ञोपवीत पहने हुए, सविधि यज्ञ में प्रवृत्त पूजकों के विघ्न निवारण करने वाले और साधकों को सिद्धि प्रदान करने वाले बटुकनाथ की जय हो। ध्यात्वा जपेत सुसहृष्टः सर्वान् कामान् वाप्नुयात् आयुरारोग्यमैश्वर्य सिद्ध्यर्थम विनियोजेत। विनियोग। अस्य श्री बटुक भैरव नामाष्टशतका पदुद्धारण स्तोत्र मंत्रस्य बृहदारण्यक ऋषिः श्री बटुक भैरवो देवता अनुष्टुप छन्दः ह्रीं बीजं बटुकायति शक्तिः प्रणवः कीलकम् अभीष्ट सिद्ध्यर्थे पाठे जपे विनियोगः। करन्यास। ह्रं वां अंगुष्ठाभ्यां नमः ह्रीं वीं तर्जनीभ्यां स्वाहा ह्रूं वुं मध्यमाभ्यां वषट् ह्रीं वैं अनामिकाभ्यां हुं ह्रौं वौं कनिष्ठिकाभ्यां वषट् ह्रः वः करतलकर पृष्ठाभ्यां फट्। षडंगन्यास। ह्रं वां हृदयाय नमः ह्रीं वीं शीर्षे स्वाहा ह्रूं वुं शिखाय वषट् ह्रीं वैं कवचाय हुं ह्रौं वौं नेत्रत्रयाय वषट् ह्रः वः
अस्त्राय फट। नमस्कार। अति तीक्ष्ण महाकाय कल्पांत दहनोपम भैरवाय नमस्तुभ्यमनुज्ञां दातुमर्हसि। शान्तं पद्मासनस्थं शशिमुकुटधरं चोन्नतांगं त्रिनेत्रं शूलं खड्गं च वज्रं परशुमूसलके दक्षिणाङ्गे वहन्तम् नागं पाशं च घण्टां नलिनकरयुतं साङ्कुशं वामभागे नागालङ्कारयुक्तं स्फटिकमणिनिभं नौमि तत्त्वं शिवाख्यम्। ह्रीं ह्रौं नमः शिवाय। स्तोत्र। ॐ भैरवभूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रधः क्षत्रियो विराट् शमशानवासी मासाशी खर्पराशि स्मरान्तकः रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालशमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभिरूरभैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिलोचनो ज्वलनेत्रस्त्रिशिखी च त्रिलोकपः त्रिनेत्रतन्योडिम्बः शान्तः शान्तजनप्रियः बटको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगंबरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तितः सिद्धः शंकर प्रियबान्धवः अष्टमूर्तिरनिधिशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखा भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कंकालधारी मुंडी च नागयज्ञोपवीतकः जृम्भणो मोहनः स्तंभी मारणः शोभणस्तथा शुद्धो नीलांजन प्रख्यो दैत्यः मुंडभूषितः बलिभुग्ग बलिभुङ्गनाथो बालो बालपराक्रमः सर्वापत्तारुणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधिः कान्तः कामिनी वशकृद्वशी सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरितीव हि अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया ते कथितं देवी रहस्यं सार्वकामिकम् य इदं पठते स्तोत्रं नामाष्टशतमुत्तमम् न तस्य दुरितं किंचन न भूतभयं तथा न च मारीभ्यं तस्य ग्रहराजभयं तथा न शत्रुभयो भयं किंचित प्राप्नुयान् मानवः कवचित् पातकानां भयं नैव यः पठेत स्तोत्रमुत्तमम् मारी भय राज भय तथा चोराग्निजय भय उत्पातिक भय चैव तथा दुःस्वप्नजय भय बन्धने च तथा घोरे पठेत स्तोत्रमनुत्तमम् सर्वं प्रश्ममायाति भयं भैरवकीर्तनात् एकादशसहस्रं तु पुरश्चरणमुच्यते यस्त्रिसन्ध्यं पठे देवी संवत्सरमतन्द्रितः स सिद्धिमाप्नुयादिष्टां दुर्लभामपि मानवः षण्मासाता भूमिकामस्तु जपित्वा प्राप्नुयान्महिम् राजशत्रुविनाशार्थं
जपेन्मासाष्टकं यदि रात्रो वार्त्रयं भृत्यो राजानं वशमानेत् धनार्थं च सुतार्थं च दारार्थं यस्तु मानवः पठेन्मास्त्रं देवी वारमेकं तथा निशि धनं पुत्रांस्तथा दारान् प्राप्नुयान्नात्र संशयः रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् भीतो भयात् प्रमुच्येत देवी सत्यो न संशयः निगडश्चापि यो बद्धः कारागृहे निपातितः शृङ्खलाबन्धनं प्राप्तः पठेच्चेदं दिवानिशम् यान् यान् समीहते कामास्तास्तान् प्राप्नोति निश्चितम् अप्रकाश्यमिदं गुह्यं न देयं यस्य कस्यचित् स कुलिनाय शान्ताय रज्वे दम्भवर्जिने दध्यात्स्तोत्रमदं पुण्यं सर्वकामफलप्रदम् इति श्रुत्वा ततो देवी नामाष्टशतमुत्तमम् सन्तोषं परमं प्राप्य भैरवस्य प्रसादतः भैरवस्य प्रसन्ना भूत सर्वलोकमहेश्वरी भैरवस्तु प्रहृष्टो भूत सर्वज्ञः परमेश्वरः जजाप परया भक्त्या सदा सर्वेश्वरेश्वरी श्री रुद्रामलतन्त्रे आवधूधारणं नाम श्रीभटभैरवाष्टोत्तरशतनाम स्तोत्रं नमः। ओम श्री भटभैरवाय नमः। श्री भटभैरव अष्टोत्तरशतनामावलिः। ओम भैरवाय नमः। ओम भूतनाथाय नमः। ओम भूतात्मने नमः। ओम भूतभावनाय नमः। ओम क्षेत्रज्ञाय नमः। ओम क्षेत्रपालाय नमः। ओम क्षेत्रदाय नमः। ओम क्षत्रियाय नमः। ओम विराजे नमः। ओम शमशानवासिने नमः। ओम मासाशिने नमः। ओम खर्पराशिने नमः। ओम समरांतकाय नमः। ओम रक्तपाय नमः। ओम पानपाय नमः। ओम सिद्धाय नमः। ओम सिद्धिदाय नमः। ओम सिद्धिसेविताय नमः। ओम कंकालाय नमः। ओम कालशमनाय नमः। ओम कलाकाष्ठातनवे नमः। ओम कव्ये नमः। ओम त्रिनेत्र्याय नमः। ओम बहुनेत्राय नमः। ओम पिंगललोचनाय नमः। ओम शूलपाणे नमः। ओम खड्गपाणे नमः। ओम कंकालिने नमः। ओम धूम्रलोचनाय नमः। ओम अभीरवे नमः। ओम भैरवीनाथाय नमः। ओम भूतपाय नमः। ओम योगिनीपत्ते नमः। ओम धनदाय नमः। ओम धनहारिणे नमः। ओम धनवते नमः। ओम प्रतिभानवते नमः। ओम नागहाराय नमः। ओम नागकेशाय नमः। ओम व्योमकेशाय नमः। ओम कपालधृते नमः। ओम कालाय नमः। ओम कपालमालिने नमः। ओम कमनीयाय नमः। ओम कलानिध्ये नमः। ओम त्रिलोचनाय नमः। ओम ज्वलनेत्र्याय नमः। ओम त्रिशिखने नमः। ओम त्रिलोकपाय नमः। ओम त्रिनेत्रतन्याय नमः। ओम डिम्भाय नमः। ओम शांताय नमः। ओम शांतजनप्रियाय नमः। ओम बटुकाय नमः। ओम बहुवेशाय नमः। ओम खट्वांगवरधारकाय नमः। ओम भूताध्यक्षाय नमः।
ॐ पशुपते नमः। ॐ भिक्षुकाय नमः। ॐ परिचारकाय नमः। ॐ धूर्ताय नमः। ॐ दिगंबराय नमः। ॐ शौरिणे नमः। ॐ हरिणाय नमः। ॐ पाण्डुलोचनाय नमः। ॐ प्रशान्ताय नमः। ॐ शान्तिदाय नमः। ॐ सिद्धाय नमः। ॐ शंकर प्रिय बांधवाय नमः। ॐ अष्टमूर्ते नमः। ॐ निधिशाय नमः। ॐ ज्ञानचक्षुषे नमः। ॐ तपोमयाय नमः। ॐ अष्टाधाराय नमः। ॐ षडाधाराय नमः। ॐ सर्पयुक्ताय नमः। ॐ शिखिसख्ये नमः। ॐ भूधराय नमः। ॐ भूधराधीशाय नमः। ॐ भूपते नमः। ॐ भूधरात्मजाय नमः। ॐ कंकालधारिणे नमः। ॐ मुण्डिने नमः। ॐ नागयज्ञोपवीतकाय नमः। ॐ जरम्भणाय नमः। ॐ मोहनाय नमः। ॐ स्तम्भिने नमः। ॐ मारणाय नमः। ॐ शोभणाय नमः। ॐ शुद्धाय नमः। ॐ नीलाञ्जनप्रख्याय नमः। ॐ दैत्यधने नमः। ॐ मुण्डभूषिताय नमः। ॐ बलिभुजे नमः। ॐ बलिभुङ्गनाथाय नमः। ॐ बालाय नमः। ॐ बालपराक्रमाय नमः। ॐ सर्वापत्तारणाय नमः। ॐ दुर्गाय नमः। ॐ दुष्टभूतनिषेविताय नमः। ॐ कामिने नमः। ॐ कलानिधे नमः। ॐ कान्ताय नमः। ॐ कामिनीवशकृद्वशिने नमः। ॐ सर्वसिद्धिप्रदाय नमः। ॐ वैद्याय नमः। ॐ प्रभवे नमः। ॐ विष्णवे नमः। श्री रुद्रामलतन्त्रे श्रीभटभैरवानाष्टोत्तरशतनामावली नमः। ॐ हर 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 महादेव।